श्रीमन्नारायणीयं 47 दशकम् उलूखलबन्धनवर्णनम्। एकदा दधिविमाथकारिणीं मातरं समुपसीदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्य पपिवान् पयोधरौ। एकदा दधिविमाथकारिणीं is a compound word. Dadhi, the second dhas mahapranah, vimatha dhas mahapranah. Mataram samupasedivan bhavan bhamahapranah. Ekada dadhivimathakariणीं मातरं समुपसेदिवान् भवान्। स्तन्यलोलुपतया is a compound word. Nivarayan ankam etya ankametya papivan payodharau, the dhas mahapranah, this is a compound word. Stanyalolupataya nivarayan ankametya papivan payodharau. एकदा दधिविमाथकारिणीं मातरं समुपसेदिवान् भवान् स्तन्यलोलुपतया निवारयन् अङ्कमेत्य पपिवान् पयोधरौ। अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीश दहने परिसृतं धर्तुमाशु जननी जगामते। अर्धपीतकुचकुड्मले is a compound word. अर्धधास् महाप्रणः त्वयि स्निग्धहासमधुराननाम्बुजे is a compound word. स्निग्धधास् महाप्रणः मधुरधास् महाप्रणः। अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धं सेकेण्ड् धास् महाप्रणः ईश दुग्धमीश दहने परिसृतं धर्तुं धास् महाप्रणः आशु धर्तुमाशु जननी जगाम ते। दुग्धमीश दहने परिसृतं धर्तुमाशु जननी जगामते। अर्धपीतकुचकुड्मले त्वयि स्निग्धहासमधुराननाम्बुजे दुग्धमीशदहने परिसृतं धर्तुमाशु जननी जगामते। सामिपीतरसभङ्गसङ्गतक्रोधभारपरिभूतचेतसा मन्थदण्डमुपगृह्य पाटितं हन्त देव दधिभाजनं त्वया। सामिपीत रसभङ्ग भास्मा प्रणः सङ्गत क्रोधभार धा एण्ड् भार् महाप्रणः परिभूत भास्मा प्रणः चेतसा। सामिपीत रसभङ्ग सङ्गत क्रोधभार परिभूत चेतसा। मन्थदण्डम् is a compound word. धास् महाप्रणः उपगृह्य मन्थदण्डमुपगृह्य पाटितं हन्त देव दधिभाजनम् is a compound word. Dadhi the second धास् महाप्रणः भाजनं भास् महाप्रणः त्वया दधिभाजनं त्वया because of sandhi anuswara changes to न there. मन्थदण्डमुपगृह्य पाटितं हन्तदेव दधिभाजनं त्वया। सामिपीतरसभङ्गसङ्गतक्रोधभारपरिभूतचेतसा मन्थदण्डमुपगृह्य पाटितं हन्तदेव दधिभाजनं त्वया।